अमुमधिकृत्य विवक्षुरस्मि अहं श्रेयसः। आधुनिक भारतस्य निर्माणे यदा पश्यामः तदा मम मनसि पट्टाभिषेकारमय्यायाः विचारः सदा स्मरणे आगच्छति। तैः उक्तमासीत् यत् अस्माकं राष्ट्रस्य राष्ट्रपिता यदि महात्मा गान्धी अस्ति चेत् अस्य देशस्य राष्ट्रपिता महत्त्वेन महर्षि दयानन्द सरस्वती इति एव विधीयते। महर्षि दयानन्द सरस्वती महोदयानां जन्मस्तु 1484-तमे वत्सरे गुजरात प्रान्तस्य टंकारा नाम्नि ग्रामे जातः आसीत्। तेषां जीवनस्तु स्वल्पः आसीत्, परन्तु तैः यत् कार्यं कृतं तत् कार्यं तु महान् आसीत्। यतोहि मध्यकाले नानाकुत्सितरीतयः प्रचलन् आसन्, यथा जातिवाद तत्र जातिवाद आसीत्, अनन्तरम् अस्पृश्यता आसीत्, बाल्यविवाहः आसीत्, इतोपि विधवायाः कृते तत्र सतीप्रथा आसीत्, तत्र नारीणां कृते शिक्षा न दीयते आसीत्, तत्र यज्ञकरणे ब्राह्मणः एव यज्ञः कर्तुं योग्यः इति। यतोहि यज्ञस्तु श्रेष्ठतमः कर्मः विद्यते, वेदैः अपि उक्तं यज्ञो वै श्रेष्ठतमः कर्म इति। परन्तु तस्य यज्ञस्य करणे केन अधिकारः दत्तः अस्माकं कृते यदि उच्यते चेत् ते महर्षि दयानन्द सरस्वती महाभागाः एव। यतोहि तैः बाल्यकालादेव संस्कृतस्य विषये रुचिं संस्थाप्य अध्ययनं कृतवन्तः। परन्तु एकस्मिन् समये मन्दिरस्य यस्मिन् समये महाशिवरात्रिरूपकः एकः पर्व आसीत्, तदानीं ते यस्मिन् समये मन्दिरं प्रति जागरणं कृतवन्तः, तदानीं तैः दृष्टं मूर्ति अस्ति, मूर्तेः उपरि मूषकः विराजमानः अस्ति। सः मूषकं निवारयितुं न शक्नोति, तर्हि सा मूर्तिः किमर्थम् अस्माकं शक्नुमः कर्तुं शक्नोति। तर्हि तदानीं तेषां मनसि वैराग्यः जातः यत् एतत् किमर्थम्, एतत् किम् अस्ति, एतत् तु नास्ति एव। इतोपि तस्य भगिन्याः श्वशुरस्य मृत्युः अनन्तरमपि जीवने किम् अस्ति, एतत् मृत्युः जन्म मृत्युः एतत् सर्वं बन्धनमस्ति एव। जन्मनानन्तरं मृत्युः भवति, मृत्युअनन्तरं पुनः जन्म भवति, एतत् किम् अस्ति, एतत् ग्रहणेन किं वा लाभः। एतानि प्रश्नानि सोढुं तैः गृहत्यागः कृतः। गृहत्यागानन्तरं गुरुविरजानन्द सकाशात् तैः सर्वाः विद्याः अधीताः, वेदाङ्गानि च तैः अधीतानि। तर्हि तस्मादनन्तरं यदा सर्वां विद्यां समाप्य ते गुरुदक्षिणार्थं प्रति लोन् इति स्वीकृत्य गतवन्तः, तदानीं गुरोः वचनकारणात् तैः संस्कृतस्य प्रचारे, वैदिकधर्मस्य प्रचारे एवं च सत्यस्य प्रचारे स्वजीवनं समर्पयामि इति उक्तवन्तः। तदानीं तेषां ते यथास्थितिः ते बहिर्समाजे प्रविष्टवन्तः। तदानीं शास्त्रार्थं कृत्वा सर्वान् पूर्तिं समाप्य ते आर्यसमाजनामकम् एकां संस्थापनां कृतवन्तः 5सप्तत्यधिक-1800 संवत्सरे बम्बईनगरे। तर्हि तस्याः संस्थायाः मुख्य उद्देशः किं? कृण्वन्तो विश्वमार्यम् इत्येव। आर्यः नामक श्रेष्ठपुरुषः, यतोहि आर्यः श्रेष्ठः, वयं तु सर्वे श्रेष्ठाः एव, परन्तु श्रेष्ठः कदा भवति? श्रेष्ठतायाः एकः परिशीलनं मापदण्डः यत् भवति तत् भवति यः वेदानाम् अनुसरणं करोति, यः शास्त्रानुसारेण स्वजीवनं यापयति, सः एव श्रेष्ठः। तर्हि श्रेष्ठानां समाजः कुत्र अस्ति चेत् आर्यसमाजः एव, यत्र जातिविषये चिन्तनं भवति, यत्र अस्पृश्यता न भवति, यत्र सर्वेषां कृते समाजकल्याणकार्यार्थं बोधः भवति, उद्बोधः भवति, विद्वांजनाः आगच्छन्ति, तत्र उद्बोधनं कुर्वन्ति, तदेव आर्यसमाजः इति। यतोहि तत्र उत्तरभारते आर्यसमाजस्य प्रचारः प्रसारः जातः अस्ति, दक्षिणभारते हैदराबादपर्यन्तमेव जातः। इतोपि अधुना पर्यन्तमपि अत्र कुत्रापि नैव द्रष्टुं शक्यते आर्यसमाजः कुत्र अस्ति चेत् एतत्। यतोहि
तेषां विषये तेषां सेवायाः विषये यावत् वक्तुं शक्यते तावत् तु स्वल्पमेव, यतोहि ते महर्षिणः सन्ति आधुनिकभारतस्य। अद्यापि वयं बहवः ग्रन्थान् पठामः, यत् बाल्यानां कृते ते एकं ग्रन्थं रचितमस्ति व्यवहारवान्। तत्र स्वल्पं यथा व्यवहारे आगच्छेत्, यथा सत्यं वदनीयम् असत्यं न वदनीयम्, इतोपि व्यवहारः कथं भवेत्, वरिष्ठानां कृते भवति, शिक्षकाणां कृते कथं भवति, तत्सर्वं तस्मिन् पुस्तके वर्णितमस्ति। इतोपि ते तु महर्षिणः सन्ति, ते संस्कृते एव मुख्य अध्ययनं कृतमस्ति, परन्तु अन्येषां कृते तस्मिन् समये आर्यभाषा नाम हिन्दीभाषायाः सङ्कलनं बहु आसीत्। इति कारणात् तैः यत् ग्रन्थं रचितं तत्तु आर्यभाषायामेव आसीत्, परन्तु